చారుక కుంకుమతో నియతారుణితాతుల నీలతను కమలాయతలోచన లోకపతే విజయీ భవ వెంకట శైలపతే స చతుర్ముఖ షణ్ముఖ పంచముఖ ప్రముఖాఖిల దైవత మౌలిమణే శరణాగత వత్సల సారనిధే పరిపాలయ మాం వృషశైలపతే అతివేలతయా తవ దుర్విషహైరను వేలకృతైరపరాధశతైః భరితం త్వరితం వృషశైలపతే పరయా కృపయా పరిపాహి హరే కృతి सॉक्स कुत्र स्थापितवती तदारभ्य अन्विष्यन् अस्मि न प्राप्यते एव प्रकोष्ठे कपाटिका अस्ति खलु तस्यां कपाटिकायां द्वितीये दले स्थापितवती लब्धं वा अथवा अहमेव आगत्य दद्यां वा न न लब्धं भाग्यम् अस्तु अहं गत्वा आगच्छामि बाय हां आम शुभदिनम् हे प्रणव क्रीडा पर्याप्त शालायानम् आगमिष्यति स्यूतः सज्जः वा जलकूपीं स्वीकृतवान् वा ओ यानम् आगतमेव अहं प्रस्थानं करोमि हे तिष्ठ जलं त्यक्त्वा नगच्छतु कूपी कुत्र अये कूपी रिक्ता अस्ति प्रणव तिष्ठ अहम् आगता कूप्यां जलं पूरयित्वा आनेष्यामि भाग्यं विना बाधां प्रस्थितवान् श्वश्राः कृते चायं करिष्यामि आर्द्रकं कुत्र अत्रैव स्थापितवती खलु लब्धम् हरि ओम लिपिके वदतु कः विशेषः कृति ह्यः आरभ्य सन्देशं प्रेषयन्ती एव अस्मि भवत्याः प्रत्युत्तरम् एव नास्ति किमर्थम् एवं वा अहं किञ्चित् ह्यः सायम् आरभ्य एव भवती अन्तर्जालसम्पर्के नास्ति सत्यम् अहं किञ्चित् व्यस्ता आसम् किमर्थं कः विशेषः हे कृति अस्माकं शालामित्राणां गणः अस्ति खलु तत्र वयं सर्वे अपि मिलित्वा अस्मिन् भानुवासरे प्रवासार्थं गमिष्यामः इति चिन्तनं कृतवन्तः सर्वाः सिद्धाः सन्ति भवत्याः अङ्गीकारं प्रतीक्षमाणाः स्मः ओ अस्मिन् भानुवासरे वा मम पुत्रस्य बैडमिंटन कक्षा अस्ति अन्यान्यपि कानिचन कार्याणि सन्ति अतः मम आगमनं सन्देहः एव अये कृति तथा न वदतु एकमेव दिनं खलु अस्माकं मेलनमेव अपरूपं सत्यं परन्तु हे मम अन्य दूरवाणी आगच्छन्ती अस्ति अहं पुनः अनन्तरं दूरवाणीं करिष्यामि हा अस्तु भवतु श्वश्रु चायं स्वीकरोतु हा ददातु धन्यवादः समीचीनमस्ति वा उष्णता किञ्चित् न्यूना अस्ति ददातु पुनः उष्णीकृत्य आनीष्यामि चिन्ता नास्ति अहम् एवमेव पिबामि कृति ह्यः रात्रौ भवती गुलिकामेव न दत्तवती अहं तथैव शयनं कृतवती एवं खलु क्षम्यताम् अहं विस्मृतवती इदानीं दास्यामि अस्तु अस्तु श्वश्रु ददातु ददातु धन्यवादः
कृति तत्र पश्यतु तत्विग्रहं सम्यकेव न स्थापितं किञ्चित् वामतः भ्रामयतु हाँ हाँ इतोपि किञ्चित् इतोपि किञ्चित् इदानीं सम्यक् जातं हाँ कृति तत्र पश्यतु सा पुष्पधानी अपि अग्रे आगता अस्ति किञ्चित् एतावत् भवतु वा इतोपि पृष्ठतः इतोपि इदानीं सम्यक् जातं कृति तत् उपधानं ददातु किञ्चित् तद् न तत्र विद्यते खलु तस्मिन् पार्श्वे पार्श्वे तद् न न न एतत् तत्र विद्यते खलु तद् आम् आम् ददातु ददातु हे मास्तु मास्तु तदेव ददातु श्वश्रु यत्किमपि वा भवतु तेन किं कः भेदः भवति सत्यं सम्यक् एव उक्तवती कः भेदः करोति श्वश्रु किं वदन्ती अस्ति भवती अहं न अवगच्छामि कृते अहं ग्रामतः एतद् गृहं यदा आगतवती तदारभ्य पश्यन्ती अस्मि भवती प्रातः त्वरया उत्थाय अल्पाहारं भोजनं सर्वं सज्जीकृत्य कार्यालयं गच्छति ततः पुनः आगत्य सर्वाणि गृहकार्याणि करोति मध्ये किञ्चिदपि विश्रान्तिं न स्वीकरोति सर्वानपि ओवर् केर् करोति वानपि अपेक्षाधिकं पालयति तथा नास्ति श्वश्रु मत्पक्षतः कस्यापि खेदः न भवेत् अहं सर्वानपि सन्तोषयेयम् इत्येव मम आशा तदर्थं भवती अधिकं प्रेशर् किमर्थं स्वीकरोति पर्फेक्ट् भवेयम् इति अहं न जानामि पश्यतु कृते भवती भवत्याः कार्याणि कर्तव्यानि निर्वहतु अन्यत् सर्वं त्यजतु अधिकचिन्ता मास्तु किं सर्वं त्यक्ष्यामि वा आम् कथं बहु सरलं श्वश्रु भवती कथं सर्वदापि एतावत् शान्ता भवति तन्नाम इत्युक्ते सर्वेषां निर्वहणं कथं कृतवती शान्ततया महाकुटुम्बं शाला बालाः कार्याणि एतत् सर्वं तस्य पृष्ठभूमिकायां किञ्चन रहस्यम् अस्ति वदामि कमपि न वदतु इट्स् बिकास् ऐ डोण्ट् केर् अहं कस्यापि विषयस्य परिगणनं न करोमि किम् सत्यं भवती न विश्वसिति अहं यदा भवत्याः वयस्का आसम् भवत्याः अपेक्षया अधिकतया उद्विग्ना भवामि स्म अहं पर्फेक्ट् दोषरहिता भवेयम् इति निर्णीतवती आसम् दोषरहिता माता दोषरहिता पत्नी दोषरहिता स्नुषा इत्येवम् परन्तु गच्छता कालेन सः भावः भाराय अभवत् भारकारणतः अशान्तिः सर्वदापि सन्त्रस्ता भवामि स्म ततः कस्मिंश्चित् दिने दर्पणस्य पुरतः स्थित्वा आत्मानं दृष्टवती किं जातं मम अहं पूर्वम् एतादृशी न आसम् परन्तु अधुना सर्वदा अपि स्ट्रेस्ड् भवामि सर्वेषां तोषणव्याजेन आत्मानं विस्मृतवती अलम् एतावता मम परिवर्तनं भवेत् एव इति निश्चितवती अग्रिमदिनादारभ्य मम कार्याणि निर्वहामि स्म किन्तु मम कार्येषु केऽपि लघु दोषाः भवन्ति चेत् अहम् अधिकचिन्तां न करोमि स्म ततः यावत् वा व्यस्तता भवेत् मन्निमित्तं किञ्चित् समयं रक्षामि स्म मम इष्टानि कार्याणि करोमि स्म बहिः गन्तव्यम् इति भासते चेत् अहं वितौट् मिस् गच्छामि स्म अन्ये किं चिन्तयेयुः इति विषयस्य परिगणनं न करोमि स्म सम्यक् ओ लिपिकायाः दूरवाणी स्वीकरणीया नास्ति त्यजतु ए किमर्थं त्यक्तव्या अहं सम्भाषणं करोमि हरि ओं कृति प्रवासविषये किं चिन्तितवती किं निर्णीतवती अहं कृत्याः श्वश्रूः वदामि सा स्नानार्थं गतवती ओ एवं वा भगिनी तर्हि अहम् अनन्तरं दूरवाणीं करिष्यामि ए मास्तु मास्तु तिष्ठतु कृती माम् उक्तवती
भवत्याः दूरवाणी आगमिष्यति, मम निर्णयं श्रावयतु इति। कृती भानुवासरे प्रवासार्थम् आगमिष्यति। तस्याः पुत्रस्य बैडमिंटन क्लासेस तस्य उत्तरदायित्वं मह्यं दत्तवती, अहं तं नेष्यामि। ओ बहु धन्यवादः भगिनी। धन्यवादः श्वश्रू।